गीता श्लोक अध्याय 15। ऊर्ध्वमूलमधशाखम् अश्वत्थं प्राहुरभयं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्च ऊर्ध्वं प्रसिताश्च शाखा गुणा प्रभिद्धा विषय प्रवाला अधश्च मूलनिनुषन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्ये तथोपलभ्यते नान्तोर्न चादि न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलं मसङ्गशस्त्रेण दृढेन छित्त्वा।